श्री सीतारामाभ्यां नमः। श्रीमदाञ्जनेयाय नमः। अमलकनकवर्णं प्रज्वलत्पावकाक्षं सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नं रणरचनसुगात्रं कुण्डलालङ्कृताङ्गं परजयकरवालं रामदूतं नमामि। रामदूतं नमामि। श्रीरामचन्द्रचरणाम्बुजमत्तभृङ्ग श्रीराममन्त्रजपशील भवाब्धिपूत श्रीजानकी हृदयतापनिवारमूर्ते श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीरामदिव्यचरितामृतास्वादलोल श्रीरामकिङ्करगुणाकरदीनबन्धो श्रीरामभक्तजगदेकमहोग्रशौर्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। सुग्रीवमित्रकपिशेखरपुण्यमूर्ते सुग्रीवराघवसमागमदिव्यकीर्ते सुग्रीवमन्त्रिवरशूलकुलाग्रगण्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। भक्तार्तिभञ्जनदयाकरयोगिवन्द्य श्रीकेसरी प्रियतनूजसुवर्णदेह श्रीभास्करात्मजमनोऽम्बुजचर्चरीक श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीमारुतप्रियतनूजमहाबलाढ्य मैनाकवन्दितपदाम्बुजदण्डितारिं श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्ग श्रीवीरधीर हनुमन् तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामपादाब्जसेवनपरस्य परात्परस्य श्री अञ्जनाप्रियसुतस्य सुविग्रहस्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च आदित्यविश्ववसुरुद्रसुरर्षिसङ्घाः सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिम्। श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीगौतमच्यवनतुम्बुरुनारदात्रिमैत्रेयव्यासजनकादि महर्षिसङ्घाः गायन्ति हर्षभरितास्तव दिव्यकीर्तिम्। श्रीवीरधीर हनुमन् तव सुप्रभातम्। भृङ्गावली च मकरन्दरसं पिबेद्यं कूजन्त्युदारमधुरं चरणायुधाश्च। देवालये घनगभीरसुशङ्खघोषः श्रीवीरधीर हनुमन् तव सुप्रभातम्। पम्पा सरोवरसुपुण्यपवित्रतीर्थमादाय हेमकलशैश्च महर्षिसङ्घाः तिष्ठन्ति त्वच्छरणपङ्कजसेवनार्धम्। श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजात कपिवीरसुपिङ्गलाक्ष सञ्जीवनाय रघुवीरसुभक्तवर्या श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीसीतारामाभ्यां नमः। श्रीमदाञ्जनेयाय नमः। अमलकनकवर्णं प्रज्वलत्पावकाक्षं सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नं रणरचनसुगात्रं कुण्डलालङ्कृताङ्गं परजयकरवालं रामदूतं नमामि। रामदूतं नमामि। श्रीरामचन्द्रचरणाम्बुजमत्तभृङ्ग श्रीराममन्त्रजपशील भवाब्धिपोत श्रीजानकी हृदयतापनिवारमूर्ते श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीरामदिव्यचरितामृतास्वादलोल श्रीरामकिङ्करगुणाकरदीनबन्धो श्रीरामभक्तजगदेकमहोग्रशौर्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। सुग्रीवमित्रकपिशेखरपुण्यमूर्ते सुग्रीवराघवसमागमदिव्यकीर्ते सुग्रीवमन्त्रिवरशूलकुलाग्रगण्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। भक्तार्तिभञ्जनदयाकरयोगिवन्द्य श्रीकेसरी प्रियतनूज सुवर्णदेह श्रीभास्करात्मज मनोऽम्बुजचर्चरीक श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीमारुतप्रियतनूज महाबलाढ्य मैनाकवन्दितपदाम्बुजदण्डितारिन् श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्ग श्रीवीरधीर हनुमन् तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामपादाब्जसेवनपरस्य परात्परस्य श्रीअञ्जनाप्रियसुतस्य सुविग्रहस्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च आदित्यविश्ववसुरुद्रसुरर्षिसङ्घाः सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिं श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीगौतमच्यवनतुम्बुरुनारदात्रिमैत्रेयव्यासजनकादि महर्षिसङ्घाः गायन्ति हर्षभरितास्तव दिव्यकीर्तिं श्रीवीरधीर हनुमन् तव सुप्रभातम्। भृङ्गावली च मकरन्दरसं पिबेद्यं कूजन्त्युदारमधुरं चरणायुधाश्च देवालये घनगभीरसुशङ्खघोषः श्रीवीरधीर हनुमन् तव सुप्रभातम्। पम्पासरोवरसुपुण्यपवित्रतीर्थमादाय हेमकलशैश्च महर्षिसङ्घाः तिष्ठन्ति त्वच्छरणपङ्कजसेवनार्धं श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजात कपिवीरसुपिङ्गलाक्ष सञ्जीवनाय रघुवीरसुभक्तवर्या श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्री सीतारामाभ्यां नमः। श्रीमदाञ्जनेयाय नमः। अमलकनकवर्णं प्रज्वलत्पावकाक्षम्। सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नं रणरचनसुगात्रं कुण्डलालङ्कृताङ्गं परजयकरवालं रामदूतं नमामि रामदूतं नमामि। श्रीरामचन्द्रचरणाम्बुजमत्तभृङ्ग श्रीराममन्त्रजपशील भवाब्धिपूत श्रीजानकी हृदयतापनिवारमूर्ते श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीरामदिव्यचरितामृतास्वादलोल श्रीरामकिङ्करगुणाकरदीनबन्धो श्रीरामभक्तजगदेकमहोग्रशौर्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। सुग्रीवमित्रकपिशेखरपुण्यमूर्ते सुग्रीवराघवसमागमदिव्यकीर्ते सुग्रीवमन्त्रिवरशूलकुलाग्रगण्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। भक्तार्तिभञ्जनदयाकरयोगिवन्द्य श्रीकेसरी प्रियतनूजसुवर्णदेह श्रीभास्करात्मजमनोऽम्बुजचर्चरीक श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीमारुतप्रियतनूजमहाबलाढ्य मैनाकवन्दितपदाम्बुजदण्डितारिं श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्ग श्रीवीरधीर हनुमन् तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामपादाब्जसेवनपरस्य परात्परस्य श्री अञ्जनाप्रियसुतस्य सुविग्रहस्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च आदित्यविश्ववसुरुद्रसुरर्षिसङ्घाः सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिं श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीगौतमच्यवनतुम्बुरुनारदात्रिमैत्रेयव्यासजनकादि महर्षिसङ्घाः गायन्ति हर्षभरितास्तव दिव्यकीर्तिं श्रीवीरधीर हनुमन् तव सुप्रभातम्। भृङ्गावली च मकरन्दरसं पिबेद्यं कूजन्त्युदारमधुरं चरणायुधाश्च। देवालये घनगभीरसुशङ्खघोषः। श्रीवीरधीर हनुमन् तव सुप्रभातम्। पम्पा सरोवरसुपुण्यपवित्रतीर्थमादाय हेमकलशैश्च महर्षिसङ्घाः तिष्ठन्ति त्वच्छरणपङ्कजसेवनार्धम्। श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजात कपिवीरसुपिङ्गलाक्ष सञ्जीवनाय रघुवीरसुभक्तवर्या। श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्री सीतारामाभ्यां नमः। श्रीमदाञ्जनेयाय नमः। अमलकनकवर्णं प्रज्वलत्पावकाक्षं सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नं। रणरचनसुगात्रं कुण्डलालङ्कृताङ्गं परजयकरवालं रामदूतं नमामि। रामदूतं नमामि। श्रीरामचन्द्रचरणाम्बुजमत्तभृङ्ग श्रीराममन्त्रजपशील भवाब्धिपोत श्रीजानकी हृदयतापनिवारमूर्ते श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीरामदिव्यचरितामृतास्वादलोल श्रीरामकिङ्करगुणाकरदीनबन्धो श्रीरामभक्तजगदेकमहोग्रशौर्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। सुग्रीवमित्रकपिशेखरपुण्यमूर्ते सुग्रीवराघवसमागमदिव्यकीर्ते सुग्रीवमन्त्रिवरशूलकुलाग्रगण्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। भक्तार्तिभञ्जनदयाकरयोगिवन्द्य श्रीकेसरी प्रियतनूज सुवर्णदेह श्रीभास्करात्मजमनोऽम्बुजचर्चरीक श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीमारुतप्रियतनूज महाबलाढ्य मैनाकवन्दितपदाम्बुजदण्डितारिम् श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्ग श्रीवीरधीर हनुमन् तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामपादाब्जसेवनपरस्य परात्परस्य श्रीअञ्जनाप्रियसुतस्य सुविग्रहस्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च आदित्यविश्ववसुरुद्रसुरर्षिसङ्घाः सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिं श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीगौतमच्यवनतुम्बुरुनारदात्रिमैत्रेयव्यासजनकादि महर्षिसङ्घाः गायन्ति हर्षभरितास्तव दिव्यकीर्तिं श्रीवीरधीर हनुमन् तव सुप्रभातम्। भृङ्गावली च मकरन्दरसं पिबेद्यं कूजन्त्युदारमधुरं चरणायुधाश्च देवालये घनगभीरसुशङ्खघोषः श्रीवीरधीर हनुमन् तव सुप्रभातम्। पम्पासरोवरसुपुण्यपवित्रतीर्थमादाय हेमकलशैश्च महर्षिसङ्घाः तिष्ठन्ति त्वच्छरणपङ्कजसेवनार्धं श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजात कपिवीरसुपिङ्गलाक्ष सञ्जीवनाय रघुवीरसुभक्तवर्या श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्री सीतारामाभ्यां नमः। श्रीमदाञ्जनेयाय नमः। अमलकनकवर्णं प्रज्वलत्पावकाक्षं सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नं रणरचनसुगात्रं कुण्डलालङ्कृताङ्गं परजयकरवालं रामदूतं नमामि। रामदूतं नमामि। रामचन्द्रचरणाम्बुजमत्तभृङ्ग श्रीराममन्त्रजपशील भवाब्धिपोत श्रीजानकी हृदयतापनिवारमूर्ते श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीरामदिव्यचरितामृतास्वादलोल श्रीरामकिङ्करगुणाकरदीनबन्धो श्रीरामभक्तजगदेकमहोग्रशौर्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। सुग्रीवमित्रकपिशेखरपुण्यमूर्ते सुग्रीवराघवसमागमदिव्यकीर्ते सुग्रीवमन्त्रिवरशूलकुलाग्रगण्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। भक्तार्तिभञ्जनदयाकरयोगिवन्द्य श्रीकेसरी प्रियतनूजसुवर्णदेह श्रीभास्करात्मजमनोऽम्बुजचर्चरीक श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीमारुतप्रियतनूजमहाबलाढ्य मैनाकवन्दितपदाम्बुजदण्डितारिं श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्ग श्रीवीरधीर हनुमन् तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामपादाब्जसेवनपरस्य परात्परस्य श्रीअञ्जनाप्रियसुतस्य सुविग्रहस्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च आदित्यविश्ववसुरुद्रसुरर्षिसङ्घाः सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिं श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीगौतमच्यवनतुम्बुरुनारदात्रिमैत्रेयव्यासजनकादि महर्षिसङ्घाः गायन्ति हर्षभरितास्तव दिव्यकीर्तिं श्रीवीरधीर हनुमन् तव सुप्रभातम्। भृङ्गावली च मकरन्दरसं पिबेद्यं कूजन्त्युदारमधुरं चरणायुधाश्च देवालये घनगभीरसुशङ्खघोषः श्रीवीरधीर हनुमन् तव सुप्रभातम्। पम्पासरोवरसुपुण्यपवित्रतीर्थमादाय हेमकलशैश्च महर्षिसङ्घाः तिष्ठन्ति त्वच्चरणपङ्कजसेवनार्धम् श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजात कपिवीरसुपिङ्गलाक्ष सञ्जीवनाय रघुवीरसुभक्तवर्या श्रीवीरधीर हनुमन् तव सुप्रभातम्।